गणाधिपतये नमः। नैवेद्यं निवेदयामि। शुद्धोदकास्नानं समर्पयामि। आपोहिष्ठाभयो भुवस्तानमुज्झे ददातना महेरणाय चक्षुषे जगत्कारणमुचितम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ఇప్పుడు పుష్పాలు తీసుకోండి రెడ్డి తీసుకోండి సార్ రాజేంద్రాయ నమః ఓం వక్రతుండాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం స్కందపూర్వాయ నమః ఓం శ్రీ మహా స్వామి శరణం స్వామి అయ్యప్ప శరణం స్వామి శరణం స్వామి అయ్యప్ప శరణం ఓం దేవీం వాజమణేంద్ర దేవాస్తాం విశ్వరూపాపశోదంతి తాడో భద్రేష మోర్జం దుహానా ధేనుర్వాగస్వాన్ ఉపసిష్టదైతు అయమానాయ స్వాహ వ్యానాయ స్వాహ సమానాయ స్వాహ బ్రాహ్మణ్యే నమః मध्ये मध्ये पाणिं समर्पयामि श्री महागणाधिदेवताभ्यो नमः यदा सत्यं वच्मे ऋतं वच्मे अवत्वं मां माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः तमेव केवलं दत्तासि तमेव केवलं हत्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं सा पुष्पं అందులోనే गंगाय नमः यमुनाय नमः विष्णवे नमः सरस्वत्यै नमः सिन्धवे नमः कावे श्री विजयोभूति ध्रुवाणी धर्म धर्मः हृदय सकल कल्याण भाजन नेत्रजायते परिषत् समजन नित्यं रजामि शरणं हरिं सर्वदा కానీ మౌనంలో ఉండడం అనేటువంటి చాలా ఇంపార్టెంట్ స్వామి దీపం భవస్వరం గణాదేం భౌర్వముచ్చార్య వర్ణయదాయుః స్వస్తి ఇంద్రో వృద్ధశ్రవ స్వస్తి నఃపూషా విశ్వవేదాః ఓం శ్రీ మహాగణాధిపతయే నమః अगजानन पद्मार्कं गजाननमहर्निशं अनेकदन्तं भक्तानामेकदन्तमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ओं श्री महागणाधिपतये नमः ध्यायामि गंगाय नमः गंगे च यमुने च मूल प्रकृत्यै नमः आदि वराहाय नमः आदि कूर्माय नमः अनन्ताय नमः पृथिव्यै नमः ओम सर्वावस्था अंगदोभिवा ऐश्वर्यपुण्डरीकाक्षं स्वाख्याभ्यन्तरस्य
అమ్మాయి सिद्ध्यर्थं मम गृहे श्री महागणाधिपति पूजाह्यं कर्म करिष्यमाणा तद्वेन श्री वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी पूजाह्यं कर्म करिष्यमाणा గురుస్వామి राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इंद्रश्चाग्निश्चराष्ट्रं धारयतां ध्रुवम् निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुरोम् अक्षितలు చేతులు పట్టుకోండి అందరూ पुंडरीकाक्षं सभाख्याभ्यांतरशुचिः वाटर चलन पुंडरीकाक्ष पुंडरीकाक्ष पुंडरीकाक्षाय नमः पूजनंदु प्रथम पूजनीकु जतुम देवा पूजनंदु प्रथम पूजनीकु जतुम देवा स्वामी स्वामी ఒక కొబ్బరికాయ తీసుకోండి వినాయక రావా వినాయక రావా అజ్ఞానము పాపము కరుణించరావా అవశిష్యం అవపశ్చాత్తాత్ అవపురస్తాత్ అవోత్తరాత్తాత్ అవదక్షిణాత్తాత్ भद्रं कर्ण्या विष्णुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुं सस्तनूभिः यशेव देवहिदम्मनामनेस्य अनुषानामनेस्य विविञ्चितेजनामनेस्य सह कुटुम्बानां మీరు కూడా అందరూ మీ గోత్రము మీ పేర్లు అనుకోండి సహ కుటుంబానాం క్షేమ స్థైర్య వీర్య मूर्तये नमः श्री महागणाधिदेवता आदन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं तदञ्जवरदम् अधः कलशाराधना कलशस्य मुखे विष्णु कंठे रुद्रसमास्थिता मूले तत्रस्थो ब्रह्म ब्रह्मासि तम ज्ञानमयो विज्ञानमयोसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयवेश्यति सर्वं जगदिदं त्वयि वैष्णवदेवताभ्यो नमः कुलदेवताभ्यो नमः मण्डलदेवताभ्यो नमः मातापितृभ्यो नमः श्रीगुरुभ्यो नमः सर्वेभ्यो
वर्तमानस्य अद्य प्राप्ते द्वितीयपरार्धे श्वेतवैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे सर्वसम्पदं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं పరిపూజ కార్యక్రమం ముగిసి మట్టి తీశావా మట్టి బొమ్మను చేశావా మనిషిని కోసావా మట్టి
Bye.
स्वामिने नमः। प्राद्वारे ओम ह्रीं श्रीं शांतिद्वाराय नमः। ओम ह्रीं श्रीं भारश्रियाय नमः। ओम ह्रीं श्रीं धात्रे नमः। ओम ह्रीं श्रीं चिचक्षे नमः। ओम ह्रीं श्रीं मायाशक्तिये नमः। ओम ह्रीं श्रीं क्रियाशक्तिये नमः।
यच्च भव्यम् उतामृतत्वशेषानः यदन्नेन तिरोहति एतावानस्य महिमा अदोज्जायाङ्गुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतो शासनानशने अभि तस्मात् ॐ ह्रीं श्रीं बलद्वाराय नमः ॐ ह्रीं श्रीं द्वारश्रियाय नमः ॐ ह्रीं श्रीं चण्डाय नमः ॐ ह्रीं श्रीं प्रचण्डाय नमः पश्चिमद्वारे ॐ ह्रीं श्रीं ऊर्ध्वद्वाराय नमः ॐ ह्रीं श्रीं द्वारश्रियाय नमः ॐ ह्रीं श्रीं बलाय नमः ॐ ह्रीं श्रीं प्रबलाय नमः आरोग्यद्वारे ॐ ह्रीं श्रीं आरोग्यद्वारे नमः गं गंगाय नमः यं यमुनाय नमः तं केसरेभ्य नमः मध्यमकर्णिकायां वं वास्तुपुरुषाय नमः मं कूर्माय नमः अं अनंताय नमः पं पृथिव्ये नमः क्षं क्षीरसागराय नमः शं श्वेतदीपाय नमः रं रत्नमं उपाय नमः कं कल्पवृक्षाय नमः पीठपादेषु आग्नेयपादे धर्माय नमः नैऋतिपादे ज्ञानाय नमः वायव्यपादे वैराग्याय नमः ईशान्यपादे ऐश्वर्याय नमः पीठगात्रेषु प्राग्भागे अधर्माय नमः पश्चिमदिग्भागे अज्ञानाय नमः उत्तरदिग्भागे अनैश्वर्याय नमः अनैश्वर्याय नमः श्री हरिहरसुतनानंद चित्तनय्यप्प स्वामी नमः तन्मध्ये श्री हरिहरपुत्र अय्यप्प स्वामी नमः आं बीजं ह्रीं शक्ति क्रों कीलकं दिव्ये विनियोगं आं अंगुष्ठाभ्य नमः ह्रीं तर्जनीभ्य नमः क्रों मध्यमाभ्य नमः आं अनामिकाभ्य नमः ह्रीं कनिष्ठकाभ्य नमः क्रों करतलकरपृष्ठाभ्य नमः ओं दयाय नमः ह्रीं शिरसे स्वाहा क्रों शिखायै वषट् आं कवचाय भूं ह्रीं नेत्रत्रयाय वौषट् क्रों अस्त्राय पट् ओं भूर्भुवस्सुः इति दिक्वलः ओम श्री हरिहरसुतनानंद चित्तनय्यप्प स्वामी नमः असुनैदे पुनरस्मान् चक्षुः पुनः प्राणमिहिनो देहि भोगं झोक् पश्येम सूर्यमुच्चरन्तम् अनुमते हृदयान् स्वस्तिः अमृतं वयः प्राणा अमृतमापः प्राणानेव यदा स्थानमुपस्मयते सांगं सायुधं सवाहनं श्री हरिहरपुत्र अय्यप्प स्वामी अवाहितो भव अवकृतितो भव साहित्यो भव सन्निहितो भव सन्निरुद्धो भव सुप्रसन्नो भव वरदो भव स्थिरासनं कुरु प्रसीद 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 ओम सोनो मंडल मच्छगं त्रिनयनं दिव्यांबर अलांकृतं देवं पुष्पचरेक्षुकार्मारूढं भीमं शास्तारं शरणं नमामि सततं त्रैलोक्य सम्मोहः ओम यं सं हम लं शं श्री हरिहरसुतनानंद चित्तनय्यप्प स्वामी नमः ओम गुरुं नमः पराय गोत्रे नमः स्वाहा ओम गुरुं नमः पराय गोत्रे नमः स्वाहा ओम गुरुं नमः पराय गोत्रे नमः स्वाहा श्री हरिहरसुतनानंद चित्तनय्यप्प स्वामी प्राण प्रतिष्ठन्तु अस्यां मूर्तौ श्री हरिहरपुत्र अय्यप्प स्वामी जीवस्तिष्ठन्तु स्वामी शास्ता सन्निधिलो अभिषेकं धर्मशास्ता सन्निधिलो अभिषेकं शास्ता अभिषेकं सोमपुष्टियं भवाभाजस्य संगते सद्यो जातं प्रवक्ष्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमां भवोद्भवाय नमः क्षीराभिषेक प्रियरे
विष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरप्रणमायो गुंसितारिषत् वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः कालाय नमः कलविकरणाय धूपं दीपं नैवेद्यम् चित्रेण पवित्रेण वसा सूर्यस्य रश्मिभिः त्वाम् अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः आज्याभिषेकप्रियणे संतोषदे मधुनक्तमुदोषसे मधुमत्पार्धि भगुं रजः मधुच्छौरस्तु नप्पितागुं अस्तु सूर्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तेराभिषेक प्रिये स्वादुर्मित्राय वरुणाय वायवे बृहस्पते मधुमागुं अदाभ्यः ईशान सर्वविद्यानामीश्वरेकं सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो शर्कराभिषेक प्रिये बृहस्पति प्रसूतास्तादामुच्यत्वगुं हसः स्वामी शरणमय्यप्पा नीराभिषेक प्रियने शरणं शरणं शरणमय्यप्पा स्वामी शरणं शरणमय्यप्पा शरणं शरणं शरणमय्यप्पा स्वामी शरणं शरणमय्यप्पा विश्वतो कृत्वा यादो अच्चरिष्यत पश्चात् भूमिपतो पुरः यत्पुरुषेण हविषा देवा यज्ञवतन्वद
वसन्तो अस्यासीदाज्यं ग्रीष्म इद्वशरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसविरकृताः देवायद्यज्ञं दल्वाणा अबध्नन् पुरुषं पशं तयज्ञं परेषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयस्ते तस्माद्यज्ञात् सर्वहुता संवृतं पुरुषराज्यं पशुमुस्ताकुश्चक्रे वायव्या आरण्यात् ग्राम्यात् जय तस्माद्यज्ञात् सर्वहुता रुजसामान्ययज्ञरे चन्दांसयज्ञरे तस्मात् जाता अजावयः यत्पुरुषं व्यदनुः कतिदां व्यकल्पयन् मुखङ्गिमस्य कौ बाहो कौरो बाधा उच्यते ब्राह्मणस्य मुखमासीत् बाहो राजन्यकृतः पूर्वोदरस्य यद्वैषः तद्व्यागं शूद्रो अजायत चन्द्रमा मनसो जाता चक्षुः सूर्यो न जायत मुखादिन्द्रश्च अग्निश्च प्राणात् वायुर्जायत नाभ्या आसीत् अन्तरिक्षं शीर्ष्णोदेव समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपसस्तु पारे सर्वाणि रूपाणि विजित्य धीरा नामानि कृत्वापि वदन् यदा आस्ते धाता पुरस्ताद्य मुराजहार विक्रसः तमेवं विद्वान् अमृतः भवति नान्यः पन्था विद्यते याय अजेयमानो बहुधा विजायते तस्य धीराः परिजायन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये इदं ब्राह्मणधनयुक्तां एवाग्रे नरब्रुवन् यस्वैवं ब्राह्मणो विद्याद्यो अहोरात्रे बालिभे नक्षत्राणि रूपम् आल्तच्छय्योरावृणीवये गातुं यज्ञाय गातुं यज्ञपदये दैवशान्ति शरणं शरणं